त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति नश्वारपरधरार्थेन्दुलसितं तथा तारेण युक्तम् एतत्तव मनुष्यरूपं गहारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चाम्यरूपम् बिन्दुरुद्धररूपम् नादस्सन्धानम् सगुंहिता सन्धिः शैखा गणेशविद्या कनकऋषिः वज्रगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुरहस्तं बिभ्राणं पाशमङ्कुशं सब्रह्मपूजाय कल्पते सर्वतः सुखमेतते काममतीते कन्दमनेन साधयेत् अनेन गणपतिमभिषिञ्जति शवाग्नि भवति सृत्या मनस्संजपति सविद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माचारणं विद्यात् अभिभेदि कदाचनेति यो दूर्वाङ्कुरैर्यजति यस्याज्यसमिद्भिर्यजति स सर्वं लभते अष्टो ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यगृहे महानद्या प्रतिमा संविदौ वाजत्वा शुद्धमन्त्रो भवति महाविघ्नात्मवर्षते दुष्टभागं सस्तनोभिः क्षेमदेवहितं यदायुः अस्ति नः पूषा विश्ववेदाः अस्ति न बृहस्पतिर्दधातु अर्घ्यजलेन समस्तदेवतानामस्त्रेण प्रोक्ष्य ॐ आधारशक्तये नमः। क्षीरोदशिरविग्रहां मौलबीजाङ्कुराकारां वरधामभयप्रदाम् आशाङ्कुशधरां शक्तिं क्रियामाधाररूपिणीं ॐ ह्रीं आधारशक्तये नमः। पूर्वादियष्टदिक्षु ॐ हां अनन्ताय नमः ॐ हां वासुकिने नमः ॐ हां दक्षगाय नमः ॐ हां कार्कोटकाय नमः ॐ हां शङ्खपाकाय नमः ॐ हां कुलिकाय नमः ॐ हां पद्माय नमः ॐ हां महापद्माय नमः तन्मध्ये ईशान्याम् ॐ हां अनन्तासनाय नमः श्रीगन्धं कलां दैकनालकं भावकण्डकं शुद्धमाया महापद्मं अनेकदलसङ्कुलं तन्मध्ये गमनं देहं विभुं व्याप्य स्थितं दुदः देवं सेवासने अनन्तं नीलदं गाढं सहस्रमणिमण्डितं हृदयाङ्गलिनं युक्तं एकवक्त्रं चतुर्भुजं तन्मध्ये ॐ हां अनन्ताय नमः विचित्रकेसरि प्रज्ञाने अन्योन्यं वृषधरिहिनः कृतत्वेदादिरूपेण देवस्यासनपादुकान् निदगात्मेरदारालीदारजिह्माकृतिं स्मरन् आग्नेयादीशपर्यन्तं कोणे हृदयदाग्रमम् ॐ हां धर्माय नमः ॐ हां ज्ञानाय नमः ॐ हां वैराग्याय नमः ॐ हां ऐश्वर्याय नमः ॐ हां पद्माय नमः ॐ हां अधर्माय नमः ॐ हां अज्ञानाय नमः ॐ हां अवैराग्याय नमः ॐ हां अनैश्वर्याय नमः। त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति नश्वारपरधरार्थेन्दुलसितं तथा तारेण युक्तम् एतत्तव मनुष्यरूपं गहारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चाम्यरूपम् बिन्दुरुद्धररूपम् नादस्सन्धानम् सगुंहिता सन्धिः शैखा गणेशविद्या कनकऋषिः वज्रगायत्री छन्दः श्रीमहागणपतिर्देवता
ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुरहस्तं बिभ्राणम्